शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघबर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथम्। अथ पुत्रदा एकादशी माहात्म्यम्। युधिष्ठिर उवाच कथिता वै त्वया कृष्ण सफलैकादशी शुभा कथयस्व प्रसादेन शुक्ला पौषस्यया भवेत्। किं नाम को विदिस्तस्य को देवस्तत्र पूज्यते कस्मै तुष्टो ऋषिकेशस्त्वमेव पुरुषोत्तमः। श्रीकृष्ण उवाच शृणुराजन् प्रवक्ष्यामि शुक्ला पौषस्य या भवेत् तस्या विधिं महाराज लोकानां च हिताय वै। पूर्वेण विधिना राजन् कर्तव्यैषा प्रयत्नतः पुत्रदेति च नाम्नासौ सर्वपापहरा परा। नारायणोऽधिदेवोऽस्य कामदः सिद्धिदायकः नातः परतरा काचित् त्रैलोक्ये सचराचरे विद्यावन्तं यशस्वन्तं करोति तं नरं हरिः। यः करोति पुत्रदाय व्रतं कल्याणकारकम्। शृणुराजन् प्रवक्ष्यामि कथां पापहरां परां। पुरी भद्रावती नाम्नी राजा तत्र सुकेतुमान् तस्य राज्ञोऽथ राज्ञी च शैव्यानां नीतिविश्रुता पुत्रहीनेन राज्ञा च कालो नीतो मनोरथे। नैवात्मजं नृपो लेभे वंशकर्तारमेव च तेनैव राज्ञा धर्मेण चिन्तितो बहुकालतः। किं करोमि क्व गच्छामि सुतप्राप्तिः कथं भवेत् न राष्ट्रेण पुरे सौख्यं लेभे राजा सुकेतुमान्। शैव्यया कान्तया सार्धं प्रत्यहं दुःखितो भवत् अपुत्रस्य हितं नास्ति इह लोके परत्र च। ताबुभौ दम्पती नित्यं चिन्ताशोकपरायणौ पितरस्तु जलं दत्तं कवोष्णमुपभुञ्जते। राज्ञः पश्चान्न पश्यामो युष्मान् सन्तर्पयिष्यति कः करिष्यति श्राद्धादीन् पितृकार्यान् तदा तु नः। इत्येवं संस्मरन्तोऽस्य पितरो दुःखिनो भवन् इत्येवं संस्मरन्तोऽस्य पितरो दुःखिनो भवन् तेषां तद्दुःखमूलं च ज्ञात्वा राजा प्यतप्यत। न बान्धवा न मित्राणि न चैव सुहृदस्तथा रोचन्त्येतस्य भूपस्य न गजा सपदातयः। नैराश्यं भूपतेस्तस्य मनस्यैव मजायत नरस्य पुत्रहीनस्य नास्ति वै जन्मनः फलम्। अपुत्रस्य गृहं शून्यं हृदयं दुःखितं सदा
पितृदेव मनुष्याणां नान्यत्वं सुतं विना तस्मात् सर्वप्रयत्नेन सुतमुत्पादयेन्नरः इह लोके यशस्तेषां परलोके शुभगतिः एषां तु कर्मकर्तॄणां पुण्यं जन्म शतोद्भवम् आयुरारोग्यसम्पच्च तेषां गेहे प्रवर्तते पुत्रपौत्राश्च लोकाश्च भवेयुः पुण्यकर्मणां पुण्यं विना च न प्राप्तिर्विष्णुभक्तिं विना तथा पुत्राणां सम्पदो वापि विद्यायास्तीति मे मतिः एवं विचिन्त्यमानोऽसौ राजा शर्मन्न लब्धवान् प्रत्यूषे चिन्तयेद्राजा निशीथे चिन्तयत्तथा ततश्चात्मविनाशं वै विचार्यथ सुकेतुमान् आत्मघाते दुर्गतिं च चिन्तयित्वा तदा नृपः दृष्ट्वात्मद्देहं प्रक्षीण मपुत्रत्वं तथैव च पुनर्विचार्यात्मबुद्ध्या ह्यात्मनो हितकारणम् अश्वारूढस्ततो राजा जगामगहनं वनम् पुरोहितादयः सर्वे न जानन्ति गतं नृपम् गम्भीरे विपिने राजा मृगपक्षी निसेविते विचचार तदा तस्मिन् वने वृक्षान् विलोकयन् वटानस्वत्थ बिल्वांश्च खर्जूरान् पनसांस्तथा बकुलान् सप्तपर्णांश्च तिन्दुकांस्तिलकानपि सालांस्तालांस्तमालांश्च ददर्श सरलान् नृपः इङ्गुदीन् ककुभांश्चैव श्लेष्मातकविभीतकान् शल्लकीकरमर्दांश्च पाटलान् खदिरानपि शाखांश्चैव पलासांश्च शोभितान् ददृशे नृपः मृगव्याघ्रवराहांश्च सिंहांच्छाकान् मृगानपि ददर्श भुजगान् राजा वल्मीकदमिनिसृतान् ददर्श भुजगान् राजा वल्मीकदभिनिसृतान् तथा वनगजान् मत्तान् कलभै सह सङ्गतान् गवयान् कृष्णसारान् गा शृगालान् शशकानपि वनमार्जारकान् क्रूरान् झल्लकांश्चमरानपि यूथपांश्च चतुर्दन्तान् करीडिगडमध्यगान् तान् दृष्ट्वा चिन्तयामास ह्यात्मनः सह गजान् नृपः तेषां सव्यचरन् मध्ये राजा शोकमवापः महदाश्चर्यसंयुक्तं ददर्श विपिनं नृपः क्वचित् शिवारुतं शृण्वन्नुलूकविरुतं तथा तांस्तान् पक्षिगणान् पश्यन् बभ्रामवनमध्यगः एवं ददर्श गहनं नृपो मध्यं गतेरवो सुतृढभ्यां पीडितो राजा इतस्तेतश्च धावति चिन्तयामास नृपति संशुष्कगलकन्धरः मया तु किं कृतं कर्म प्राप्तं दुःखं यदीदृशं मया चत्तोषिता देवा यज्ञै पूजाभिरेव च तथैव ब्राह्मणा दानैस्तोषितामिष्टभोजने
प्रजाश्चैव यथा कालं पुत्रवत् परिपालिता कस्माद् दुःखं मया प्राप्त मीदृशं दारुणं महत् इति चिन्ता परो राजा जगामाथाग्रतो वनम् सुकृतस्य प्रभावेण सरोदृष्टं मनोरमम् मानसं स्पर्धमानं च पद्मिनी परिशोभितं कारण्डवैश्चक्रवाकै राजहंसैश्च नादितं मकरैर्बहुभिर्युक्तं मत्स्यैर्जलचरैर्युतं समीपे सरसस्तत्र मुनीनामाश्रमान् बहून् ददर्श राजा लक्ष्मीवान् निमित्तै शुभशं शिविः सव्यात् परतरं चक्षु प्रास्फुरच्च तथा करः स्फुरितस्तस्य राज्ञश्च शंसितं शुभलक्षणं तस्य तीरे मुनीन् दृष्ट्वा कुर्वाणान्नैगमं जपम् अवतीर्य हयात् तस्मान् मुनीनामग्रतस्थितः पृथक् पृथक् भवन्ति स मुनींस्तां छ संसितव्रतान् पृथक् पृथक् भवन्ति स मुनींस्तां संसितव्रतान् कृताञ्जलिपुटो भूत्वा दण्डवच्च प्रणम्य सः हर्षेण महताविष्टो बभूव नृपसत्तमः तमूचुस्तेऽपि मुनयः प्रसन्ना स्मो वयं तव कथयस्वाद्य वैराजन् यत्ते मनसि वर्तते राजोवाच केयूयमग्रतपसः किमाख्या भवतामपि किमर्थमागता यूयं वदन्तु मम तत्त्वतः मुनय उचुः विश्वे देवा वयं राजन् स्नानार्थमिह चागताः माघो निकटमायात एतस्मात् पञ्चमेहनि अद्य एकादशी राजन् पुत्रदानामनामतः पुत्रं ददात्यसौ शुक्ला पुत्रदा पुत्रमीच्छताम् राजोवाच एष वै संशयो मह्यं सुतस्योत्पादने महान् यदि तुष्टा भवन्तो मे पुत्रो वै दीयतां तदा मुनय उचुः अस्मिन्नेव दिने राजन् पुत्रदा नाम वर्तते एकादशीति विख्याता क्रियतां व्रतमुत्तमम् आशीर्वादेन चास्माकं केशवस्य प्रसादतः अवश्यं तव राजेन्द्र पुत्रप्राप्तिर्भविष्यति इत्येवं वचनात् तेषां कृतं राज्ञव्रतं शुभम् द्वादश्यां पारणं कृत्वा मुनिन्नत्वा पुनः पुनः आजगाम गृहं राजा राज्ञी गर्भं समादधो मुनीनां वचनेनैव पुत्रदाया प्रभावतः पुत्रो जातस्तथा काले तेजस्वी पुण्यकर्मकृत् पितरं तोषयामास प्रजापालो बभूव सः एतस्मात् कारणाद् राजन् कर्तव्यं पुत्रदा व्रतं लोकानां च हितार्थाय तवाग्रे कथितं मया एतद् व्रतं तु ये मर्त्या कुर्वन्ति पुत्रदाभिधम् तेषां चैव भवेत् पुत्रो ह्यवश्यं मोक्षभागिनां पठनाच्छ्रवणाद्राजन् नश्वमेधफलं लभेत् इह लोके सुखं प्राप्य परलोके महीयते
इहलोके सुखं प्राप्य परलोके महीयते। ओम जय जय श्री भविष्योत्तर पुराणे श्री कृष्णार्जुन संवादे पौष शुक्ल एकादश्या पुत्रदानाम् न्याय एकादश्या महात्म्यं संपूर्णम्। हरि ओम तत्सत्।